प्रत्यक्षं ब्रह्म वदिष्यामि कृतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तारः वदतु अवतु माम् अवतु भक्तारः ॐ शान्ति शान्ति शान्तिः श्रीशान्त्याश्यामः वर्णस्वरः मात्राबलं सासन्धानः इत्युक्तश्रीशाध्यायः सकलौ यशः सकलौ ब्रह्मवर्चसम् अगाधस्सगुंहिताया उपनिषदं यास्यामः पञ्चदशीकरणेषु अधिलोकमधिज्योतिषमधिविद्यमधिप्रजमध्यात्मनं लोकं पूर्वरूपं उत्तररूपं आकाशस्सन्धिः वायुस्सन्धानं विद्यजतिलोकम् अथादिज्योतिषम् अग्निपूर्वरूपम् आदित्य उत्तररूपम् आपस्सन्धिः वैद्युतसंस्थानं विद्यदिज्योतिषम् अथादिविद्यम् आचार्यपूर्वरूपम् अन्तेभागुत्तररूपम् विद्यासन्धिः प्रकरणं विद्यम् अथादिप्रजम् मातापूर्वरूपम् विद्योत्तररूपम् प्रजासन्धिः प्रकरणं संस्थानं विद्यदिप्रजम् अथाध्यात्मम् अपराधनपूर्वरूपम् उत्तराधनरुत्तररूपम् वाक्सन्धिः विद्वासन्धानं नित्यध्यात्मम् इति महाभागहुंजिताः एवमेतामभागहुंजिता याख्याता वेद अन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेन अन्नाद्येन सुवर्ध्येन लोकेन यः सङ्गतां वृषभो विश्वरूपः सन्भोग्यो अमृतात् सम्बभूव समेन्द्रो मेधया कृणोतु अमृतस्य देवकारणो भूयासं शरीरं मे विदर्शनं जिह्वा मे मधुमत्तमात् कर्णाभ्यां भूय विश्वं ब्रह्मः कोशोऽधिमेधया पिहितः सुखं मे भोगाय आवहं जीवितमानाः वासागुंसि मम कावश्च अनन्तपाये च सर्वदा अतो मे प्रियभावः लोकापायुक्तः
महैति चन्द्रमः चन्द्रमसावा वसन्वाणि ज्योतिकुंसिमहीयन्ते पूरिनिवारुषः पूरयति सामान्ये सुवरिति यजोगुंसि महैति ब्रह्म ब्रह्मणा वा वसन्ते वेदा महीयन्ते पूरिति वै प्राणः भुवैश्च भानः सुवरिति ज्ञानः महैत्यन्नः अन्नेन वा सर्वे प्राणामहीयन्ते आवाहेना सदसत्सदुष्टा चतसहस्रसहस्रव्याहृतयः आयोगेन सवेद ब्रह्म सर्वेस्मै देवा बलिमावहन्ति स एषोऽन्तर्हृदयः आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्धरेण तालुके दहेशस्तरैव बलं पदे तेन्द्रयोनिः यत्रासौ केशान्तो विवर्तते यवोऽप्यशीर्षकभाले भूरिव्यग्नौ प्रतिष्ठति भुवैति वायुः सुवरित्यादित्ये महैति ब्रह्मणि आप्नोति स्वराज्यम् आप्नोति मनसस्पतिं वाक्पतिश्चक्षुष्पतिः श्रौणपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्म सत्यात्मं प्राणाराममहानन्दं शान्तिसमृद्धममृतम् इति प्राचीनयोग्यो वास्व पृथिव्यन्तरिक्षं द्यौदिशोऽवान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आपोषधयो वनस्पतिराकाशः इत्यदिबोधम् अदाध्यात्मं प्राणौ व्यानौ पादौ दानः समानः चक्षुश्रोत्रं मनोवाक् तत्सममापुंसङ्गप्रावाप्ति मध्य एतदधिविजाय ऋषिरवोचत् पान्तं वा इदगुं सर्वं पान्तेनैव पान्तर्गृणोतीति ओमिति ब्रह्म ओमिति गगुं सर्वम् ओमित्येतदनुगृह्यमवा आप्यो व्याश्रावयन्ति ओमिति सामानि गायन्ति ओहुं सोमिति शस्त्राणि सकुंसन्ति ओमित्यध्वर्योर्प्रतिगणं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रवचन्नः ब्रह्मोपाप्नवामीति ब्रह्मैवोपाप्नोति उदञ्जस्वाध्याय प्रवचने च सत्यञ्जस्वाध्याय प्रवचने च तपस्य स्वाध्याय प्रवचने च तमस्य स्वाध्याय प्रवचने च समस्य स्वाध्याय प्रवचने च अग्नियस्य स्वाध्याय प्रवचने च अग्निहोत्रस्य स्वाध्याय प्रवचने च अधिदैवस्य स्वाध्याय प्रवचने च मानुषस्य स्वाध्याय प्रवचने च प्रजास्य स्वाध्याय प्रवचने च प्रजनस्य स्वाध्याय प्रवचने च प्रजापतिस्य स्वाध्याय प्रवचने च सत्यमिति सत्यवदानादिनः तवैति तवो नित्यवो ऋषिः स्वाध्याय प्रवचने हेवेति नागो मौद्गल्यः तद्विदवः अहं वृक्षक्षरेरिव कीर्तिवृषङ्गिरेरिव ऊर्ध्वपवित्रो वाजिनीव स्वमहस्मि द्रविणपुंसवत्सलं सुमेधा अमृतो ऋषिणः इति त्रिसङ्गोर्वेदानुवसनं वेदमनुमतदार्यान्देवासिनमनुशान्ति सत्यं वद धर्मं चर स्वाध्यायान्माप्रमदः आचार्याय प्रयन्नमाभिरुद्यप्रजाधन्तमहाभ्यसेत्सि सत्यान्न प्रवदितव्यं धर्मान्न प्रवदितव्यं कुशलान्न प्रवदितव्यं भूज्यैन प्रवदितव्यं स्वाध्याय प्रवचना
पुंसो ब्राह्मणाः तेषां वयासनेन प्रतिगव्यं श्रद्धया देयम् असद्धया देयम् प्रिया देयम् संविदा देयम् अनयदिके कर्म विचित्रा भास्यात् एतत्र ब्राह्मणाः सम्मर्हिनः युक्ता आयुक्तायाः अताभ्याज्ञादेषु एतत्र ब्राह्मणाः सम्मर्हिनः युक्ता आयुक्ताः अनुक्षा धर्मकामास्युः यदा देवेषु वर्तेरन्य यदा तेषु वर्तेताः एषः